सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शङ्करं लोकशङ्करं श्रीगुरुभ्यो नमः। मूकपञ्चशती मन्दस्मितशतकम्। बध्नीमो वयमञ्जलिं प्रतिदिनं बन्धच्छिदे देहिनां कन्दर्पागमतन्त्रमूलगुरवे कल्याणकेलीभुवे कामाक्ष्या गणसारपुञ्जरजसे कामद्रुकश्चक्षुषां मन्दारस्तबकप्रभामदमुषे मन्दस्मितज्योतिषे सद्रीचेनवमल्लिकासुमनसां नासाग्रमुक्तामणेः आचार्याय मृणालकाण्डमहसां नैसर्गिकाय द्विषे स्वर्धुन्यासः युद्वने हिमरुचेः अर्धासनाद्यासिने कामाक्ष्याः स्मितमञ्जरी धवलिम अद्वैताय तस्मै नमः। कर्पूरद्युतिचातुरीमतितराम् अल्पीयसीं कुर्वती दौर्भाग्योदयमेव संविदधति दौशाकरीणां त्विषां क्षुल्लानेव मनोज्ञमल्लिनिकरान् पुल्लानपि व्यञ्जति कामाक्ष्या मृदुलस्मितांशुलहरी कामप्रसूरस्तु मे या पीनस्तनमण्डलोपरिलसत् कर्पूरलेपायते या नीले क्षणरात्रिकान्तिततिषु ज्योत्स्ना प्ररोहायते या सौन्दर्यधुनीतरङ्गततिषु व्यालोलहंसायते कामाक्ष्याः शिशिरीकरोतु हृदयं सा मे स्मितप्राचुरी येषां गच्छति पूर्वपक्षसरणिं कौमुद्वतश्वेतिमा येषां सन्ततमारुरुक्षति तुला कक्ष्यां शरच्चन्द्रमाः येषामिच्छति कम्बुरप्यसुलभाम् अन्ते वसत्प्रक्रियां कामाक्ष्या ममतां हरन्तु ममते हासत्विषमङ्कुराः आशासीमसु सन्ततं विदधति नैषाकरीं व्याक्रियां काषाणामभिमानभङ्गकलना कौशल्यमाबिभ्रति ईशानेन विलोकिता सकुतुकं कामाक्षि ते कल्मष क्लेशापायकरी चकास्ति लहरी मन्दस्मितज्योतिषाम् आरूढस्य समुन्नतस्तनतटी साम्राज्यसिंहासनं कन्दर्पस्य विभोर्जगत्त्रयजय प्राकट्यमुद्रानिदेहे यस्याश्चामरचातुरीं कलयते रश्मिच्चटा सा मन्दस्मितमञ्जरी भवतु नः कामाय कामाक्षि ते शम्भोर्या परिरम्भसम्भ्रमविदौ नैर्मल्यसीमानिधिः गैर्वाणीव तरङ्गिनी कृतमृदु स्यन्दां कलिन्दात्मजां
कल्माषीकुरुते कलङ्कसुषमां कण्ठस्थलीचुम्बिनीं कामाक्ष्यास्मितकन्दली भवतु नः कल्याणसन्दोहिनी जेतुं हारलतामिव स्तनतटीं सज्जग्मुषी सन्ततं गन्तुं निर्मलतामिव द्विगुणितां मग्ना कृपास्रोतसी लब्धुं विस्मयनीयताम् इव हरं रागाकुलं कुर्वती मञ्जुस्ते स्मितमञ्जरी भवभयं मत्नातु कामाक्षि मे श्वेतापि प्रकटं निशाकररुचां मालिन्यमातन्वती शीतापि स्मरपावकं पशुपतेः सन्दुक्षयन्ती सदा स्वाभाव्या ददराश्रितापि नमताम् उच्चैर्दिशन्ति गतिं कामाक्षि स्फुटमन्तरा स्फुरतु नः त्वन्मन्दहासप्रभा वक्त्रश्रीसरसीजले तरलित भ्रूवल्लिकल्लोलिते कालिं न ददति कटाक्षजनुषा माधुव्रतीं व्यापृतिं निर्निद्रामलपुण्डरीककुहना पाण्डित्यमाबिभ्रति कामाक्ष्याः स्मितचातुरी मम मनः कातर्यमुन्मूलयेत् नित्यं बाधितबन्धुजीवमदरं मैत्रीजुषं पल्लवैः शुद्धस्य द्विजमण्डलस्य चतिर स्कर्तारमप्याश्रिता या वै मल्यवती सदैव नमतां चेतः पुनीतेतरां कामाक्ष्या हृदयं प्रसादयतु मे सा मन्दहासप्रभा द्रुह्यन्ती तमसे मुहुः कुमुदिनी साहाय्यमाबिभ्रति यान्ति चन्द्रकिशोरशेखरवपुः सौदाङ्गणे प्रेङ्कणं ज्ञानाम्बोनिधिवीचिकां सुमनसां कूलङ्कषां कुर्वती कामाक्ष्याः स्मितकौमुदी हरतु मे संसारतापोदयम् काश्मीरद्रवदातु कर्दमरुचा कल्माषतां बिभ्रति हंसौदैरिव कुर्वती परिचितिं हारीकृतैर्मौक्तिकैः वक्षोजन्मतुषारशैलकटके सञ्चारमातन्वती कामाक्ष्या मृदुलस्मितद्युतिमयी भागीरथी भासते कम्बोर्वंशपरम्परा इव कृपा सन्तानवल्ली भुवः सम्पुल्लस्तबका इव प्रसुमरा मूर्ता प्रसादा इव वाक्पीयूषकणा इव त्रिपतगा पर्यायभेदा इव भ्राजन्ते तव मन्दहासकिरणाः काञ्चीपुरी नायिके वक्षोजे गणसारपत्ररचना भङ्गीसपत्नायिता कण्ठे मौक्तिकहारयष्टिकिरण व्यापारमुद्रायिता ओष्ठश्रीनिकुरुम्बपल्लवपुटे प्रेङ्कत्प्रसूनायिता
कामाक्षि स्फुरतां मदीयहृदये त्वन्मन्दहासप्रभा येषां बिन्दुरिवोपरि प्रचलितः नासाग्रमुक्ता मणिः येषां दीन इवादिकण्ठमयते हारः करालम्बनम् येषां बन्धुरिवोष्टयोररुणिमा दत्ते स्वयं रञ्जनम् कामाक्ष्याः प्रभवन्तु ते मम शिव उल्लासाय हासाङ्कुराः या जाड्याम्बुनिधिं क्षिणोति भजतां वैरायते कैरवैः नित्यं यां नियमेन याचयत ते कर्तुं त्रिनेत्रोत्सवम् बिम्बं चान्द्रमसञ्च वञ्चयति या गर्वेण सा तादृशी कामाक्षि स्मितमञ्जरी तव कथं ज्योत्स्नेत्यसौ कीर्त्यते आरूढारभसात्पुरपुररिपोः आश्लेषणोपक्रमे याते मातरुपैति दिव्यतटिनी शङ्काकरी तत्क्षणम् वोष्ठौ वेपयति भ्रुवौ कुटिलयति आनम्रयत्याननम् तां वन्दे मृदुहासपूरसुषमाम् एकाम्रनाथप्रिये वक्त्रेन्द्रोस्तव चन्द्रिकास्मितततिर्वल्गुस्फुरन्ती सतां स्याचेद्युक्तमिदं चकोरमनसां कामाक्षि कौतूहलम् एतच्चित्रमहर्निशं यदधिकां येषा रुचिं गाहते बिम्बोष्टद्युमणिप्रभा स्वपि च यद् बिम्बोकमालम्बते सादृश्यं कलशाम्बुधेर्वहति यत् कामाक्षि मन्दस्मितम् शोभामोष्टरुचाम्बविद्रुमभवम् एतद्भिदां ब्रूमहे एकस्मादुदितं पुरा किल पपौ शर्वपुराणपुमान् एतन्मध्य समुद्भवं रसयते माधुर्यरूपं रसम् उत्तुङ्गस्तनकुम्भशैलकटके विस्तारिकस्तूरिका पत्रश्रीजुषि चञ्चलास्मितरुचः कामाक्षि ते कोमलाः सन्ध्यादीदितिरञ्जिता इव मुहुः सान्द्राधरज्योतिषा व्यालोलामलशारदा भ्रशकल व्यापारमातन्वते क्षीरं दूरत एव तिष्ठतु कथं वैमल्यमात्रादिदं मातस्ते सह पाटवीतिमयतां मन्दस्मितैर्मञ्जुळैः किं चेयन्तु बिदास्ति दोहनवशात् एकं तु सञ्जायते कामाक्षि स्वयमर्तितं प्रणमताम् अन्यत्तु दोदुह्यते कर्पूरैरमृतैर्जगज्जननि ते कामाक्षि चन्द्रातपैः मुक्ताहारगुणैर्मृणालवलयैः मुग्धस्मितश्रीरियं श्रीकाञ्चीपुरनायिके समतया संस्तूयते सज्जनैः तत्तादृङ् मम तापशान्तिविधये
किं देवि मन्दायते मध्ये गर्भितमञ्जुवाक्यलहरीम् आद्विजरीशीतला मन्दारस्तबकायते जननि ते मन्दस्मितां शुच्चटा यस्या वर्धयितुं मुहुर्विकसनं कामाक्षि कामद्रुहः वल्गुर्वीक्षणविभ्रमव्यतिकरः वासन्तमासायते बिम्बोष्टद्युतिपुञ्जरञ्जितरुचिः त्वन्मन्दहासच्चटा कल्याणं गिरिसार्वभौमतनये कल्लोलयत्वाशु मे पुल्लन्मल्लिपि नद्दहल्लकमये मालेवयापेशला श्रीकाञ्चीश्वरि मारमर्दितुः उरो मध्ये मुहुर्लम्बते बिभ्राणा शरदभ्रविभ्रमदशां विद्योतमानाप्यसो कामाक्षि स्मितमञ्जरीकिरति ते कारुण्यधारारसम् आश्चर्यं शिशिरीकरोति जगति आलोक्य चैनामको कामं केलति नीलकण्ठहृदयं कौतूहलान्दोलितम् प्रेङ्कत्प्रौढकटाक्षकुञ्जकुहरेषु अत्यच्च गुच्चायितं वक्त्रेन्दुच्च विसिन्धुवीचिनिचये पेणप्रतानायितं नैरन्तर्य विजृम्भितस्तनतटे नैचोलपट्टायितं कालुष्यं कबलीकरोतु मम ते कामाक्षि मन्दस्मितम् पीयूषं तव मन्तरस्मितमिति व्यर्थैव सापप्रता कामाक्षि ध्रुवमीदृशं यदि भवेत् एतत् कथं वा शिवे मन्दारस्य कतालवं न सहते मत्नाति मन्दाकिनी इन्दुं निन्दति कीर्तितेऽपि कलशी पातोदिमीश्यायते विश्वेषां नयनोत्सवं वितनुतां विद्योततां चन्द्रमाः विख्यातो मदनान्तकेन मुकुटी मध्ये च सम्मान्यताम् किं जातमनेन हाससुषमाम् आलोक्य कामाक्षि ते कालङ्कीमवलम्बते खलु दशां कल्माषहीनोऽप्यसौ चेतशीतलयन्तु न पशुपतेः आनन्दजीवा तवः नम्राणां नयनाद्वसीमसु शरच्चन्द्रातपोपक्रमाः संसाराख्य सरोरुहाकर कलिकारे तुषारोत्कराः कामाक्षि स्मर कीर्तिबीजनिकराः त्वन्मन्दहासाङ्कुराः कर्मौगाख्यतमः कचाकचिकरान् कामाक्षि सञ्चिन्तये त्वन्मन्दस्मितरोचिषां त्रिभुवन क्षेमङ्करानङ्कुरान् ये वक्त्रं शिशिरश्रियो विकसितं चन्द्रातपाम्बोरुहद् द्वेषो दोषणचातुरीमिव तिरस्कर्तुं परिष्कुर्वते कुर्युर्नः कुलशैलराजतनये
कूलङ्कषं मङ्गलं कुन्दस्पर्दनचुञ्चवस्तव शिवे मन्दस्मितप्रक्रमाः एकामाक्षि समस्तसाक्षिनयनं सन्तोषयन्तीश्वरं कर्पूरप्रकरा इव प्रसृमराः पुंसामसाधारणाः कम्रेण स्नपयस्व कर्मकुहना चोरेण मारागम व्याख्याशिक्षणदीक्षितेन विदुषाम् अक्षीणलक्ष्मीपुषा कामाक्षिस्मितकन्दलेन कलुष स्फोटक्रिया चुञ्चुना कारुण्यामृतवीचिका विहरण प्राचुर्यदुर्येण माम् त्वन्मन्दस्मितकन्दलस्य नियतं कामाक्षि शङ्कामहे बिम्बः कश्चन नूतनप्रचलितः नैषाकरः शीकरः किञ्च क्षीरपयोनिधिप्रतिनिधिः स्वर्वाहिनी वीचिका बिम्बो कोऽपि विडम्ब एव कुहना मल्लीमतल्ली रुचः दुष्कर्मार्कनिसर्गकर्कशमः सम्पर्कतप्तं मिलत् पङ्कं शङ्करवल्लभी मम मनः काञ्चीपुरालङ्क्रिये अम्ब त्वन्मृदुलस्मितामृतरसे मङ्क्त्वा विधूयव्यताम् आनन्दोदयसौधशृङ्गपदवीम् आरोढुमाकाङ्क्षति नम्राणां नगराजशेखरसुते नाकालयाणां पुरः कामाक्षि त्वरया विपत्प्रशमने कारुण्यधाराः किरन् आगच्छन्तमनुग्रहं प्रकटयन् आनन्दबीजानि ते नासीरे मृदुहास एव तनुते नाते सुधाशीतलः कामाक्षि प्रतमानविभ्रमनिधिः कन्दर्पदर्पप्रसूः मुग्धस्ते मृदुहास एव गिरिजे मुष्णातु मे किल्बिषम् यं द्रष्टुं विहिते करग्रहवुमे शम्भुस्त्रपामीलितं स्वैरं कारयति स्म ताण्डवविनोद आनन्दिना तण्डुना क्षुण्णं केनचिदेव धीरमनसा कुत्रापि नानाजनैः कर्मग्रन्थिनियन्त्रितैरसुगमं कामाक्षि सामान्यतः मुग्धैर्द्रष्टुमशक्यमेव मनसा मूढस्य मे मौक्तिकं मार्गं दर्शयतु प्रदीप इव ते मन्दस्मितश्रीरियम् ज्योत्स्नाकान्तिभिरेव निर्मलतरं नैषाकरं मण्डलम् हंसैरेव शरद्विलाससमये व्याकोचमम्बोरुहं स्वच्छैरेव विकस्वरैरुडुगणैः कामाक्षि बिम्बं दिवः पुण्यैरेव मृदुस्मितैस्तव मुखं पुष्णाति शोभाबरम् मानग्रन्थिविदुन्तुदेन रभसात् आस्वाद्यमानेन वा प्रेमाडम्बरपूर्णिमाहिमकरे
कामाक्षि ते तत्क्षणम् आलोक्य स्मितचन्द्रिकां पुनरिमाम् उन्मीलनं जग्मुषे चेतशीलयते चकोरचरितं चन्द्रार्धचूडामणेः कामाक्षि स्मितमञ्जरीं तव भजे यस्यास्त्विषामङ्कुरान् आपीनस्तनपानलालसतया निःशङ्कमङ्कीशयः ऊर्ध्वं वीक्ष्य विकर्षति प्रसृमरान् उद्दामया शुण्डया सोनुस्ते बिसशङ्कयाशु कुहना दन्तावलग्रामणीः गाढाश्लेषविमर्दसम्भ्रमवशाद् उद्दाममुक्ता गुण प्रालम्बे कुचकुम्भयोर्विगलिते दक्षद्विषो वक्षसि यासक्येन पिनह्यति प्रचुरया भासा तदीयां दशां सा मे केलतु कामकोटिहृदये सान्द्रस्मितांशुच्चटाम् मन्दारे तव मन्तरस्मितरुचां मात्सर्यमालोक्यते कामाक्षि स्मरशासने च नियतः रागोदयो लक्ष्यते चान्द्रेषु द्युतिमञ्जरीषु च महान् द्वेषाङ्कुरो दृश्यते शुद्धानां कथमीदृशी गिरिसुते अशुद्धा दशा कथ्यताम् पीयूषं खलु पीयते सुरजनैः दुग्धाम्बुधिर्मथ्यते माहेशैश्च जटाकलापणिगडैः मन्दाकिनी नह्यते शीतांशु परिभूयते च तमसा तस्मादने तादृशी कामाक्षि स्मितमञ्जरी तव वचः वैदग्ध्यमुल्लङ्घते आशङ्के तव मन्दहासलहरीम् अन्यादृशीं चन्द्रिकाम् एकां रेषकुटुम्बिनी प्रतिपदं यस्या प्रभासङ्गमे वक्षोजाम्बुरुहेण ते रचयतः काञ्चिद्दशां कौड्मलीम् आस्याम्बोरुहमम्ब किञ्च शनकैः आलम्बते पुल्लताम् आस्तीर्णादरकान्तिपल्लवचये पातं मुहुर्जग्मुषी मारद्रोहिणि कन्दलत्स्मरशर ज्वालाबलिर्व्यञ्जति निन्दन्ति गणसारहारवलय ज्योत्स्ना मृणालानि ते कामाक्षि स्मितचातुरी विरहिणी रीतिं जगाहेतराम् सूर्यालोकविदौ विकासमधिकं यान्ति हरन्ति तमस् सन्दोहं नमतां निजस्मरणतः दोषाकरद्वेषिणी निर्यान्ति वदनारविन्दकुहरान् निर्धूतजाट्यान् नृणाम् श्रीकामाक्षि तव स्मितद्युतिमयी चित्रीयते चन्द्रिका कुण्टीकुर्युरमी कुबोधघटनाम् अस्मन्मनोमातिनीं श्रीकामाक्षि शिवङ्करास्तव शिवे श्रीमन्दहासाङ्कुराः ये तन्वन्ति निरन्तरं तरुणिम स्तम्भेरमग्रामणी
कुम्भद्वन्द्वविडम्बिनी स्तनतटे मुक्ताकुताडम्बरम् प्रेङ्कन्तः शरदम्बुदायिव शनैः प्रेमानिलैः प्रेरिताः मज्जन्तो मदनारिकण्ठसुषमा सिन्धौ मुहुर्मन्तरम् श्रीकामाक्षि तव स्मितांशुनिकराः श्यामायमानश्रियः नीलाम्बोदरणैः पुनीं ततयितः निर्निद्रयन्त्यञ्जसा व्यापारं चतुराननैकविहृतौ व्याकुर्वती कुर्वती रुद्राक्षग्रहणं महिषि सततं वागूर्मिकल्लोलिता उत्पुल्लं धवलारविन्दमदरी कृत्य स्फुरन्ती सदा श्रीकामाक्षि सरस्वती विजयते त्वन्मन्दहासप्रभा कर्पूरद्युतितस्करेण महसा कल्माशयत्याननम् श्रीकाञ्चीपुरनायिके पतिरिव श्रीमन्दहासोऽपि ते आलिङ्गत्यतिपीवरां स्तनतटीं बिम्बादरं चुम्बति प्रौढं रागभरं व्यनक्ति मनसः धैर्यं दुनीतेतराम् वैषद्येन च विश्वतापहरण क्रीडापटीयस्तया पाण्डित्येन पचेलिमेन जगतां नेत्रोत्सवोत्पादने कामाक्षी स्मितकन्दलैस्तव तुलाम् आरोढुमुद्योगिनी ज्योत्स्नासौ जलराशिपोषणतया दूष्यां प्रपन्ना दशाम् लावण्याम्बुजिनी मृणालवलयैः शृङ्गारगन्धद्विप ग्रामण्यश्रुतिचामरैस्तरुणिम स्वाराज्यतेजोऽङ्कुरैः आनन्दामृतसिन्धुवीचिपृशतैः आस्याब्जहंसैस्तव श्रीकामाक्षि मताणमन्दहसितैः मत्कं मनः कल्मषम् उत्तुङ्गस्तनमण्डली परिचलन् माणिक्यहारच्चटा चञ्चच्चोणिमपुञ्जमध्यसरणिं मातः परिष्कुर्वती या वैदग्ध्यमुपैति शङ्करजटा कान्तारवाटीपतत् स्वर्वापि पयसस्मितद्युतिरसौ कामाक्षि ते मञ्जुळा सन्नामैकजुषा जनेन सुलभं संसूचयन्ती शनैः उत्तुङ्गस्य चिरादनुग्रहतरः उत्पत्स्यमानं फलं प्रातं येन विकस्वरा कुसुमवत् प्रागल्भ्यमभ्येयुषी कामाक्षि स्मितचातुरी तव मम क्षेमङ्करी कल्पताम् दानुष्काग्रसरस्य लोलकुटिल भ्रूलेखया बिभ्रतः लीलालोकशिलीमुखं नववयः साम्राज्यलक्ष्मीपुषः जेतुं मन्मथमर्दिनं जननि ते कामाक्षि हासस्वयं वल्गुर्विभ्रमभूभृतो वितनुते सेनापतिप्रक्रियाम्
यन्नाकम्पतकालकूटकबली कारे चुचुम्बेन यद् ग्लान्या चक्षुषि रूषितानलशिके रुद्रस्य तत्तादृशं चेतो यत्प्रसभं स्मरज्वरशिके ज्वालेन लेलिह्यते तत्कामाक्षि तव स्मितांशुकलिका हेलाभवं प्राभवम् संभिन्नेव सुपर्वलोकतटिनी वीचीचयैर्यामुनैः सम्मिश्रेव शशाङ्कदीप्तिलहरी नीलैर्महानीरदैः कामाक्षि स्फुरिता तव स्मितरुचिः कालाञ्जनस्पर्धिना कालिम्नाकचरोचिषां व्यतिकरे काञ्चिद्दशामश्नुते जानीमो जगदीश्वरप्रणयिनी त्वन्मन्दहासप्रभां श्रीकामाक्षि सरोजिनीमभिनवः येषा यतः सर्वदा आस्येन्दोरवलोकने पशुपतेः अभ्येति सम्पुल्लतां तन्द्रालुस्तदभाव एव तनुते तद्वैपरीत्यक्रमम् यान्ति लोहितिमानमभ्रतटिनी धातुच्चटाकर्दमैः भान्ति बालकबस्तिमालिकिरणैः मेघावली शारदी बिम्बोष्टद्युतिपुञ्जचुम्बनकला शोणायमानेन ते कामाक्षि स्मितरोचिषा समदशाम् आरोढुमाकाङ्क्षते श्रीकामाक्षि मुखेन्दुभूषणमिदं मन्दस्मितं तावकं नेत्रानन्दकरं तथा हिमकरः गच्छेद्यथातिग्मतां शीतं देवि तथा यथा हिमजलं सन्तापमुद्रास्पदं श्वेतं किञ्च तथा यथा मलिनतां दत्ते च मुक्तामणिः त्वन्मन्दस्मितमञ्जरीं प्रसृमरां कामाक्षि चन्द्रातपं सन्तः सन्ततमामनन्त्यमलता तल्लक्षणं लक्ष्यते अस्माकन्न दुनोति तापमधिकं दूनोति नाभ्यन्तरं द्वान्तं तत्खलु दुःखिनो वयमिदं केनेति नो विद्महे नम्रस्य प्रणयप्ररूढकलह छेदाय पादाब्जयोः मन्दं चन्द्रकिशोरशेखरमणेः कामाक्षिरागेण ते बन्धूकप्रसवश्रियं जितवतः बंहीयसीं तादृशीं बिम्बोष्टस्य रुचिं निरस्य हसित ज्योत्स्ना वयस्यायते मुक्तानां परिमोचनं विदधतः तत्प्रीतिनिष्पादिने भूयो दूरत एव दूतमरुतः तत्पालनं तन्वती उद्भूतस्य जलान्तरादविरतं तद्दूरतां जग्मुषी कामाक्षि स्मितमञ्जरी तव कथं कम्बोस्तुलामश्नुते श्रीकामाक्षि तव स्मितद्युतिजरीं वैदग्ध्यलीलायितं पश्यन्तोऽपि निरन्तरं सुविमलं
मान्या जगन्मण्डले लोकं हासयितुं किमर्थमनिशं प्राकाश्यमातन्वते मन्दाक्षं विरहय्य मङ्गलतरं मन्दारचन्द्रादयः क्षीराब्देरपि शैलराजतनये त्वन्मन्दहासस्य च श्रीकामाक्षिवलक्षिमोदयनिदेहे किञ्चिद्बिदां ब्रूमहे एकस्मै पुरुषाय देवि सददौ लक्ष्मीं कदाचित् पुरा सर्वेभ्योऽपि ददाद्यसौ तु सततं लक्ष्मीं च वागीश्वरीं श्रीकाञ्चीपुररत्नदीपकलिके तान्येव मेनात्मजे चाकोराणि कुलानि देवि सुतरां धन्यानि मन्यामहे कम्पातीरकुटुम्बचङ्क्रमकला चुञ्चूणि चञ्चूपुटैः नित्यं यानि तव स्मितेन्दुमहसाम् आस्वादमातन्वते शैत्यप्रक्रममाश्रितोऽपि नमतां जाड्यप्रतां दूणयन् नैर्मल्यं परमं गतोऽपि गिरिशं रागाकुलं चारयन् लीलालापपुरःसरोऽपि सततं वाचम्यमान् प्रीणयन् कामाक्षि स्मितरोचिषां तव समुल्लासः कथं वर्ण्यते श्रोणी चञ्चलमेकलामुखरितं लीलागतं मन्तरं भ्रूवल्लीचलनं कटाक्षवलनं मन्दाक्षवीक्षाचनं यद्वैदग्ध्यमुखेन मन्मथरिपुं सम्मोहयन्त्यञ्जसा श्रीकामाक्षि तव स्मिताय सततं तस्मै नमस्कुर्महे श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्प्ररोहे तव स्फीतश्वेतिमसार्वभौमसरणी प्रागल्भ्यमभ्येयुषी चन्द्रोऽयं युवराजतां कलयते चेटीदुरं चन्द्रिका शुद्धा सा च सुधाजरी सहचरी साधर्म्यमालम्बते ज्योत्स्ना किं तनुते फलं तनुमताम् औष्ण्यप्रशान्तिं विना त्वन्मन्दस्मितरोचिषा तनुमतां कामाक्षिरोचिष्णुना सन्तापो विनिवार्यते नववयः प्राचुर्यमङ्कुर्यते सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते वैमल्यं कुमुदश्रियां हिमरुचः कान्त्यैव सन्दुक्ष्यते ज्योत्स्नारोचिरपि प्रदोषसमयं प्राप्यैव सम्पद्यते स्वच्छत्वं नवमौक्तिकस्य परमं संस्कारतो दृश्यते कामाक्ष्याः स्मितदीदितेर्विशदिमा नैसर्गिको भासते प्राकाश्यं परमेश्वरप्रणयिनी त्वन्मन्दहासश्रियः श्रीकामाक्षि मम क्षिणोतु ममतां वैचक्षणीमक्षयां यद्भीत्येव निलीयते हिमकरः मेघोदरे शुक्ते
मौक्तिका गर्भे मौक्तिकमण्डली च सरसी मध्ये मृणाली च सा हेरम्बे च गुहे च हर्षभरितं वात्सल्यमङ्कुरयत् मारद्रोहिणि पूरुषे सह भुवं प्रेमाङ्कुरं व्यञ्जयत् आनम्रेषु जनेषु पूर्णकरुणा वैदग्ध्यमुत्तालयत् कामाक्षि स्मितमञ्जसा तव कथं कारं मया कथ्यते संक्रुद्धद्विजराजकोऽप्यविरतं कुर्वन् द्विजैः सङ्गमं वाणी पद्धति दूरगोऽपि सततं तत्साहचर्यं वहन् अश्रान्तं पशुदुर्लभोऽपि कलयन् पत्यौ पशूनां रतिं श्रीकामाक्षि तव स्मितामृतरस स्यन्दो मयि स्पन्दताम् श्रीकामाक्षि महेश्वरी निरुपम प्रेमाकुरप्रक्रमं नित्यं यः प्रकटीकरोति सहजाम् उन्निद्रयन्माधुरीं तत्तादृक्तव मन्दहासमहिमा मातः कथं मानितां तन्मूर्नासुरनिम्नगां च कलिकाम् इन्दोश्च तां निन्दति ये माधुर्यविहारमण्डपभुवः ये शैत्यमुद्राकराः ये वैषद्यदशाविशेषसुभगाः ते मन्दहासाङ्कुराः कामाक्ष्या सहजं गुणत्रयमिदं पर्यायतः कुर्वतां वाणी गुम्पणडम्बरे च हृदये कीर्तिप्ररोहे च मे कामाक्ष्या मृदुलस्मितांशुनिकरा दक्षान्तके वीक्षणे मन्दाक्षग्रहिलाहि मद्युति मयूकाक्षे पदीक्षाङ्कुराः दाक्ष्यं पक्ष्मलयन्तु माक्षिकगुड द्राक्षाभवं वाक्षु मे सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालयेयुर्मनः जात्या शीतशीतलानि मधुराणि एतानि पूतानि ते गाङ्गाणीव पयांसि देवि पटलानि अल्पस्मितज्योतिषां येन पङ्कपरम्परामलिनितां एकाम्रनाथप्रिये प्रज्ञानात्सुतरां मदीयदिशनां प्रक्षालयन्तु क्षणा अश्रान्तं परतन्त्रिपशुपतिः त्वन्मन्दहासाङ्कुरैः श्रीकामाक्षि तदीयवर्णसमतां सङ्गेन शङ्कामहे इन्दुं नाकदुनी च शेखरयते मालाञ्च दत्तेन वैः वैकुण्ठैरवकुण्ठनं च कुरुते धूलीचयैर्भास्मनैः श्रीकाञ्चीपुरदेवते मृदुवचः सौरभ्यमुद्रास्पदं प्रौढप्रेमलतानवीनकुसुमं मन्दस्मितं तावकं मन्दं कन्दलतिप्रियस्य वदना लोके समाभाषणे श्लक्ष्णे कुङ्मलतिप्ररूढपुलके चाश्लेषणे पुल्लति किं त्रैस्रोतसमम्बिके परिणतं स्रोतश्चतुर्थं नव
पीयूषस्य समस्ततापहरणं किं वा द्वितीयं वपुः किं स्वित्विन्निकटं गतं मधुरिम अभ्यासाय गव्यं पयः श्रीकाञ्चीपुरनायकप्रियतमे मन्दस्मितं तावकं भूषा वक्त्रसरोरुहस्य सहजा वाचां सखी शाश्वती नीवी विभ्रमसन्तते पशुपतेः सौदीदृशां पारणां जीवातुर्मदनश्रियः शशिरुचेः उच्चाटनी देवता श्रीकामाक्षि गिरामभूमिमयते हासप्रभा मञ्जरी सूतिष्वेतिमकन्दलस्य वसतिः शृङ्गारसारश्रियः पूर्तिः सूक्तिजरीरसस्य लहरी कारुण्यपातो निदेहे वाटी काचन कौसुमी मधुरिम स्वाराज्यलक्ष्म्यास्तव श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभा चातुरी जन्तूनां जनिदुःखमृत्युलहरी सन्तापनं कृन्ततः प्रौढानुग्रहपूर्णशीतलरुचक नित्योदयं बिभ्रतः श्रीकामाक्षि विसृत्वरा इव करां हासाङ्कुरास्ते हठात् आलोकेन निहन्युरन्दतमसः तोमस्य मे सन्ततिम् उत्तुङ्गस्तनमण्डलस्य विलसत् लावण्यलीलानटी रङ्गस्य स्फुटमूर्ध्वसीमणिमुहुः प्राकाश्यमभ्येयुषी श्रीकामाक्षि तव स्मितद्युतिततिः बिम्बोष्टकान्त्यङ्कुरैः चित्रां विद्रुममुद्रितां वितनुते मौक्तिं वितानश्रियं स्वाभाव्यात् तव वक्त्रमेव ललितं सन्तोषसम्पादनं शम्भो किं पुनरञ्चितस्मितरुचः पाण्डित्यपात्रीकृतम् अम्बोजं स्वत एव सर्वजगतां चक्षुप्रियं भावुकं कामाक्षि स्फुरिते शरद्विकसिते कीदृग्विदं व्राजते पुंभिर्निर्मलमानसैर्विदधते मैत्रीं दृढं निर्मलां लब्ध्वा कर्मलयञ्च निर्मलतरां कीर्तिं लभन्ते तरां सूक्तिं पक्ष्मलयन्ति निर्मलतमां यत्तावकाः सेवकाः तत्कामाक्षि तव स्मितस्य कलया नैर्मल्यसीमानि देहे आकर्षन्नयनानि नाकि सदसां शैत्येन संस्तम्भयन् निन्दुं किञ्च विमोहयन् पशुपतिं विश्वार्तिमुच्चाटयन् हिंसत्संस्मृतिडम्बरं तव शिवे हासाह्वयो मान्त्रिकः श्रीकामाक्षि मदीयमानसतमो विद्वेषणे चेष्टताम् क्षेपीय क्षपयन्तु कल्मषभयानि अस्माकमल्पस्मित ज्योतिर्मण्डलचङ्क्रमास्तव शिवे कामाक्षि रोचिष्णवः पीडाकर्मट कर्म गर्म समय
व्यापारतापानल श्रीपातानवहर्षवर्षणसुधा स्रोतस्विनी शेखराः श्रीकामाक्षि तव स्मितैन्दवमहः पूरे परिस्फूर्जति प्रौढां वारिधि चातुरीं कलयते भक्तात्मनां प्रातिभम् दौर्गत्यप्रसरास्तमपटलिका साधर्म्यमाबिभ्रते सर्वं कैरवसाहचर्यपदवी रीतिं विदत्ते परम् मन्दारादिषु मन्मतारिमहिषी प्राकाश्य रीतिं निजां कादाचित् कथया विशङ्क्य बहुशः वैशद्यमुद्रा गुणः श्रीकामाक्षि तदीयसङ्गमकला मन्दीभवत्कौतुकः सातत्येन तव स्मिते वितनुते स्वैरासनावासना इन्दाणे भववीतिहोत्रनिवहे कर्मौघचण्डानिल प्रौढिं न बहुलीकृते निपतितं सन्तापचिन्ताकुलं मातर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव श्रीकामाक्षि तव स्मितद्युतिकणैः शैशिर्यलीलाकरैः भाषाया रसनाग्रकेलनजुषः शृङ्गारमुद्रासखी लीलाजातरते सुखेन नियम स्नानायमेनात्मजे श्रीकामाक्षि सुधामयीव शिशिरा स्रोतस्विनीतावकी गाढानन्दतरङ्गिता विजयते हासप्रभा चातुरी सन्तापं विरलीकरोतु सकलं कामाक्षि मच्चेतना मज्जन्ती मधुरस्मितामरदुनी कल्लोलजालेषु ते नैरन्तर्यमुपेत्य मन्मथमरुळ् लोलेषु येषु स्फुटं प्रेमेन्दुः प्रतिबिम्बितो वितनुते कौतूहलं दुर्जटेः चेतक्षीरपयोधिमन्तरचल द्राकाक्यमन्ताचल क्षोभव्यापृतिसम्भवां जननिते मन्दस्मितश्रीसुधां स्वादं स्वादमुदितकौतुकरसा नेत्रत्रयी शाङ्करी श्रीकामाक्षि निरन्तरं परिणमत् आनन्दवीचिमयी आलोके तव पञ्चसायकरिपो रुद्धामकौतूहल प्रेङ्कन्मारुतघट्टनप्रचलितात् आनन्ददुग्धाम्बुदेः काचिद्वीचिरुदञ्चति प्रतिनवा संवित्प्ररोहात्मिका तां कामाक्षि कवीश्वरा स्मितमिति व्याकुर्वते सर्वदा सूक्तिशीलयते किमद्रितनये मन्दस्मिता ते मुहुः माधुर्यागमसम्प्रदायमथवा सूक्तेर्नु मन्दस्मितम् इत्थं कामपि गाहते मम मनः सन्देहमार्गभ्रमिं श्रीकामाक्षि न पारमार्त्यसरणी स्फूर्तौ निदत्ते पदम् क्रीडालोलकृपा सरोरुहमुखी
सौदाङ्गणेभ्यः कवे श्रेणीवाक्परिपाटिकामृतजरी सूतिगृहेभ्यः शिवे निर्वाणाङ्कुरसार्वभौमपदवी सिंहासनेभ्यस्तव श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्कणेभ्यो नमः। क्रीडालोलकृपा सरोरुहमुखी सौदाङ्गणेभ्यः कवे श्रेणीवाक्परिपाटिकामृतजरी सूतिगृहेभ्यः शिवे निर्वाणाङ्कुरसार्वभौमपदवी सिंहासनेभ्यस्तव श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्कणेभ्यो नमः। आर्यामेव विभावयन् मनसि यः पादारविन्दं पुरः पश्यन्नारभते स्तुतिं सनियतं लब्ध्वा कटाक्षच्छविं कामाक्ष्या मृदुलस्मितांशुलहरी ज्योत्स्ना वयस्यान्विताम् आरोहत्यपवर्गसौधवलभीम् आनन्दवीचीमयी आर्यामेव विभावयन् मनसि यः पादारविन्दं पुरः पश्यन्नारभते स्तुतिं सनियतं लब्ध्वा कटाक्षच्छविं कामाक्ष्या मृदुलस्मितांशुलहरी ज्योत्स्ना वयस्यान्विताम् आरोहत्यपवर्गसौधवलभीम् आनन्दवीचीमयी। इति मन्दस्मितशतकं सम्पूर्णं। श्रीगुरुभ्यो नमः।